संस्कृत भाषा शिक्षण में आप सबका स्वागत है। पूर्व पाठ में हमने संख्यावाचक शब्दों का प्रयोग कैसे करना है यह जान लिया। इस पाठ में हम कई नित्य संबंधी शब्दों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतं। सज्जाः भवन्तु। संस्कृत संभाषणस्य अभ्यासं कुर्मः। पूर्वतनपाठे संख्यासु लिङ्गभेदः अस्ति इति वयं ज्ञातवन्तः। इदानीं पुनः अस्मिन् विषये एव किञ्चित् अभ्यासं कुर्मः। यथा अहं वाक्यं वदामि, अनन्तरम् एकां संख्यां लिखामि। भवन्तः संख्यावाचकं योजयित्वा तद् वाक्यं पुनरुच्चारयन्तु। यथा वचनानि सन्ति, त्रीणि इति अहं लिखामि। भवन्तः वदन्ति त्रीणि वचनानि सन्ति। वदामः वा? अस्तु, वदामः। वचनानि सन्ति। त्रीणि वचनानि सन्ति। सैनिकाः युध्यन्ति। चत्वारः सैनिकाः युध्यन्ति। महिलाः जल्पन्ति। तिस्रः महिलाः जल्पन्ति। बालिकाः क्रीडन्ति। चत्वारः बालिकाः क्रीडन्ति। चतस्रः बालिकाः क्रीडन्ति। पुनः वदन्तु। चतस्रः बालिकाः क्रीडन्ति। पाण्डवाः सन्ति। पञ्च पाण्डवाः सन्ति। शिशुः रोदिति। एकः शिशुः रोदिति। पण्डिताः चर्चां कुर्वन्ति। चत्वारः पण्डिताः चर्चां कुर्वन्ति। उत्तमम्। नाविकाः नौकां चालयन्ति। त्रयः नाविकाः नौकां चालयन्ति। भगिन्यः कथां रचयन्ति। चतस्रः भगिन्यः कथां रचयन्ति। भूतानि सन्ति। पञ्चभूतानि सन्ति। ऋषयः प्रसिद्धाः। सप्त ऋषयः प्रसिद्धाः। नर्तक्यः नृत्यन्ति। तिस्रः नर्तक्यः नृत्यन्ति। इदानीं भवन्तः एकं, द्वे, त्रीणि, चत्वारि एतेषां संख्यावाचकानाम् उपयोगं कृत्वा वाक्यानि रचयन्तु। भवती वदतु। मम हस्ते कङ्कणद्वयम् अस्ति। उत्तमम्। अत्र 5 अङ्गुल्यः सन्ति। अहं मित्रे गुणद्वयम् इच्छामि। मम समीपे 3 कुञ्चिकाः सन्ति। मम गृहसमीपे 4 देवालयाः सन्ति। देवालयाः सन्ति। मम गृहसमीपे 4 देवालयाः सन्ति। चतस्रः दिशः सन्ति। उत्तमम्। मम गृहे 3 दूरवाण्यः सन्ति। अहं 4 पुण्यक्षेत्राणि दृष्टवती। मम गृहे 1 वृक्षः अस्ति। उत्तमम्। सरोवरे 4 बालकाः तरन्ति। अशोकस्तम्भे 4 सिंहोदनानि सन्ति। उत्तमम्। वैद्यालये 4 वैद्याः सन्ति। मम गृहे 4 घटाः सन्ति। उत्तमम्। मम भगिनीद्वयं महाविद्यालये पठति। वृक्षे मर्कटद्वयं क्रीडति। उत्तमम्। मार्गे 4 बालिकाः संस्कृते जल्पन्ति। संस्कृतेन जल्पन्ति। संस्कृतेन जल्पन्ति। पुनः वदतु। मार्गे 4 बालिकाः संस्कृतेन जल्पन्ति। उत्तमम्। मम हस्ते एका घटी अस्ति। मम गृहे चुल्लिद्वयमस्ति। मार्गे 3 यानानि सन्ति। उत्तमम्। वयमिदानीं संख्यासम्बन्धे एकां क्रीडां क्रीडामः।
अत्र एकं कोष्टकम् अस्ति। तत्र 1 तः 100 पर्यन्तं संख्याः लिखिताः सन्ति, किन्तु संख्याः अव्यवस्थितक्रमेण सन्ति। अहं संख्यां वदामि, जनद्वयम् आह्वयामि। यः शीघ्रं संख्यायाः अन्वेषणं करोति तस्य जयः। क्रीडामः? भवती आगच्छतु, भवान् आगच्छतु। अहं संख्यां वदामि, भवन्तः सर्वे मौनम् उपविशन्तु। 62। मौनं तिष्ठन्तु। न न न न वक्तव्यम्। समयः नास्ति। समीचीनं। रेवत्याः जयः। पुनः जनद्वयम् आगच्छतु। अष्टाविंशतिः। अत्र मौनं तिष्ठन्तु। अष्टाविंशतिः। कः? श्रीधर महोदय अन्विष्टवान्। भवत्याः जयः नास्ति। हस्तं निष्कासयतु भवती। भवान् अन्विष्टवान्। उत्तमम्। इदानीं रविः, मेखला च आगच्छतु। पञ्चपञ्चाशत्। न न न न न न मेखलायाः जयः। दर्शयतु कुत्र अस्ति। बहु उत्तमम्। इदानीं राजलक्ष्मी भगिनी, भवान् च आगच्छताम्। अष्टनवतिः। न वदन्तु, अत्र मौनं तिष्ठन्तु। मौनं मौनं न। समीचीनं। भवतः नाम किं? नागराजस्य जयः। अद्य क्रीडा समाप्ता। अन्यमेकं नूतन अंशं जानीमः। धनस्यूतः अस्ति। अहं गच्छामि। अहं यत्र गच्छामि तत्र धनस्यूतं नयामि। यत्र गच्छामि तत्र धनस्यूतं नयामि। अहं यत्र गच्छामि तत्र संस्कृतेन एव वदामि। यत्र तत्र। माता गच्छति। माता यत्र गच्छति तत्र शिशुं नयति। भक्तः यत्र यत्र देवं पश्यति तत्र तत्र नमस्कारं करोति। यत्र यत्र कोलाहलः भवति तत्र तत्र आरक्षकाः धावन्ति। यत्र तत्र। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अत्र बहूनि चित्राणि सन्ति। अहं शब्दद्वयं वदामि। चित्रस्य साहाय्येन यत्र तत्र योजयित्वा वाक्यानि वदन्तु। वदतु। दीपः, अंधकारः। यत्र दीपः अस्ति तत्र अंधकारः नास्ति। मधुरं, पिपीलिकाः। यत्र मधुरं भवति तत्र पिपीलिकाः भवन्ति। मन्दिरं, भक्ताः।
यत्र मन्दिरम् अस्ति तत्र जनाः गच्छन्ति। उत्तमं। सङ्गीतसभा जनाः। यत्र सङ्गीतसभा अस्ति तत्र जनाः सम्मिलन्ति। उत्तमं। दीपः कीटाः। यत्र दीपः अस्ति तत्र कीटाः भवन्ति। उत्तमम्। उद्यानं जनाः। यत्र उद्यानवनम् अस्ति तत्र जनाः सञ्चरन्ति। मन्त्री सेवकाः। यत्र मन्त्री भवति तत्र सेवकाः अपि भवन्ति। अरण्यं वृक्षाः। यत्र अरण्यं भवति तत्र वृक्षाः अपि भवन्ति। उत्तमं। पूजा घण्टानादः। यत्र पूजा भवति तत्र घण्टानादः भवति। उत्तमं। रामः आञ्जनेयः। यत्र रामः भवति तत्र आञ्जनेयः अपि भवति। उत्तमं। वृष्टिः सस्यसमृद्धिः। यत्र वृष्टिः भवति तत्र सस्यसमृद्धिः भवति। पुष्पं भ्रमरः। यत्र पुष्पं भवति तत्र भ्रमरः आगच्छति। इदानीं यत्र तत्र उपयुज्य भवन्तः स्ववाक्यानि रचयन्तु। भवती वदतु। यत्र भोजनमस्ति तत्र जनाः गच्छन्ति। उत्तमं। यत्र आतङ्कवादः भवति तत्र शान्तिः कथं भवति? उत्तमं। यत्र रोगी भवति तत्र वैद्यः चिकित्सा करोति। वैद्यः चिकित्सां करोति। पुनः वदतु। यत्र रोगी भवति तत्र वैद्यः चिकित्सां करोति। उत्तमं। यत्र शुचिः अस्ति तत्र स्वास्थ्यं भवति। यत्र वृक्षः अस्ति यत्र वृक्षः अस्ति तत्र छाया अपि भवति। उत्तमं। यत्र पुत्री गच्छति तत्र अहमपि गच्छामि। समीचीनं। यत्र शाटिका आपणं पश्यामि तत्र गच्छामि। यत्र शाटिका आपणं पश्यामि तत्र अहं गच्छामि। यत्र उत्सवः भवति तत्र कोलाहलः अपि भवति। यत्र अपघातः भवति तत्र जनाः सम्मिलन्ति। यत्र जलं भवति तत्र मत्स्याः भवन्ति। यत्र तीर्थक्षेत्राणि सन्ति तत्र जनाः अपि भवन्ति। यत्र विपणिः भवति तत्र आपणमपि भवति। आपणाः अपि भवन्ति। पुनः वदतु। यत्र विपणिः अस्ति तत्र आपणाः अपि भवन्ति। यत्र सैनिकाः भवन्ति तत्र आयुधानि भवन्ति। यत्र महिला सम्मर्दः तत्र कोलाहलः भवति। यत्र संस्कृतगोष्ठी भवति तत्र अहं गच्छामि। यत्र नगरं भवति तत्र मालिन्यं भवेदेव। यत्र कार्यम् अस्ति तत्र श्रमजीविनः सन्ति। यत्र पाकशाला अस्ति तत्र मधुराणि भक्ष्याणि भवन्ति। उत्तमं। यत्र चोराः सन्ति तत्र आरक्षकाः अपि भवन्ति। उत्तमम्। यत्र अतिवृष्टिः भवति तत्र। वदतु। यत्र अतिवृष्टिः भवति तत्र जनाः दुःखिताः भवन्ति। उत्तमं। यत्र अतिवृष्टिः भवति तत्र गृहाणि पतन्ति। उत्तमं। वदति वा? यत्र अतिवृष्टिः भवति तत्र मन्त्र्याः धनसाहाय्यं करोति। मन्त्रिणः धनसाहाय्यं कुर्वन्ति। वदतु। यत्र अतिवृष्टिः भवति तत्र मन्त्रिणः धनसाहाय्यं कुर्वन्ति। उत्तमं। यत्र अतिवृष्टिः भवति तत्र महती हानिः भवति। उत्तमं। यत्र अतिवृष्टिः भवति तत्र आहारसमस्या उत्पद्यते। उत्तमं। यत्र अतिवृष्टिः भवति तत्र महान् प्रवाहः भवति। यत्र अतिवृष्टिः भवति तत्र मन्त्रिणः विमानयानेन गच्छति। यत्र अतिवृष्टिः भवति तत्र जनाः म्रियन्ते। यत्र अतिवृष्टिः भवति
तत्र कृषिक्षेत्राणां परिस्थितिः दारुणा भवति। दारुणा भवति। दारुणा भवति। पुनः वदतु। यत्र अतिवृष्टिः भवति तत्र कृषिक्षेत्राणां परिस्थितिः दारुणा भवति। उत्तमम्। यत्र अतिवृष्टिः भवति तत्र धनहानिः भवति। उत्तमम्। यत्र तत्र, जहां वहां, इस अर्थ में इन दोनों शब्दों का प्रयोग किया जाता है। जैसे यत्र तत्र, माता गच्छति, माता यत्र गच्छति तत्र शिशुं नयति। भक्तः यत्र यत्र देवं पश्यति तत्र तत्र नमस्कारं करोति। यत्र यत्र कोलाहलः भवति तत्र तत्र आरक्षकाः धावन्ति। अब आप लोग कई दृश्य देखेंगे जिनमें इन शब्दों का प्रयोग बार बार किया गया है। यत्र विद्वज्जनो नास्ति श्रेष्ठस्तत्राल्पधीरपि निरस्तपादपे देशे एरण्डोऽपि द्रुमायते। यत्र विद्वज्जनो नास्ति श्रेष्ठस्तत्राल्पधीरपि निरस्तपादपे देशे एरण्डोऽपि द्रुमायते। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवानीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवानीतिर्मतिर्मम। संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु। संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु। यत्र यत्र गच्छसि पश्य तत्र संस्कृतम्। संस्कृते संरक्षणं कुरु, संस्कृते संरक्षणं कुरु। संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु। संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। वयमिदानीम् एकं सुभाषितं शृणुमः। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। क्षणत्यागे कुतो विद्या कणत्यागे कुतो धनम्। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। क्षणत्यागे कुतो विद्या कणत्यागे कुतो धनम्। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य तात्पर्यम् एवमस्ति। मानवाः
प्रतिक्षणमपि विद्यासम्पादनं कुर्यात्। क्षणात्मकः कालः नष्टः चेतपि विद्यायाः सम्पादनं न भवति। एवमेव कणं कणं योजयित्वा धनसम्पादनं कुर्यात्। एकस्य कणस्य त्यागः भवति चेतपि धनस्य सम्पादनं न भवति। एवं मनुष्यः प्रतिक्षणं विद्यासम्पादनं कुर्यात्, प्रतिकणं धनसम्पादनं कुर्यात्। क्षणस्य त्यागेन कुतः विद्या, कणस्य त्यागेन कुतो धनम्। सुभाषित का अर्थ, मनुष्य को हर एक पल में भी विद्या ग्रहण करना चाहिए और एक एक कण के रूप में धन का संग्रह करना चाहिए। यदि क्षण का त्याग किया जाता है तो विद्या का अभ्यास नहीं हो सकता और एक एक कण का त्याग करने से धन का संग्रह नहीं हो सकता। अधुना एकां कथां कथयामि, सावधानं शृण्वन्तु। कश्चन ग्रामः आसीत्। तत्र एकः युवकः आसीत्। युवकस्य नाम दुर्गादासः। दुर्गादासः अतीव बुद्धिमान् आसीत्। एकदा सर्वे ग्रामीणाः रात्रौ निद्रामग्नाः आसन्। तदा कुतश्चित् चोरः चोरः इति कश्चन आक्रोशध्वनिः श्रुतः। तदा ग्रामीणाः सर्वे ध्वनिं श्रुत्वा शीघ्रम् उत्थाय दण्डः, लवित्रम् इत्यादीनि आयुधानि स्वीकृत्य यतः ध्वनिः श्रुतः तत्र समायाताः। तत्र दुर्गादासं दृष्ट्वा सर्वे ग्रामीणाः पृष्टवन्तः, चोरः कुत्र अस्ति इति। तदा दुर्गादासः एकं न्यग्रोधवृक्षं दर्शितवान्। सर्वे ग्रामीणाः न्यग्रोधवृक्षं परितः तथा स्थितवन्तः यथा तत्र विद्यमानः चोरः धावितुं न शक्नुयात्। चन्द्रप्रकाशे कोऽपि चोरः न दृष्टः, किन्तु न्यग्रोधवृक्षस्य मूले कश्चन महान् व्याघ्रः आसीत्। सः कथमपि पलायनं करोमि इति चिन्तयित्वा पलायनं कर्तुम् उद्युक्तः आसीत्। तदा तेषु जनेषु अन्यतमः उक्तवान्, केभ्यश्चित् दिनेभ्यः पूर्वम् एषः व्याघ्रः एकं जनं मारितवान्, अपरः व्रणितः कृतः, अतः एषः व्याघ्रः अवश्यं मारणीयः इति। तदा सर्वे ग्रामीणाः व्याघ्रं परितः स्थित्वा आयुधैः सम्यक् ताडितवन्तः। तथा ताडितवन्तः यथा उत्थाय धावितुम् अशक्तः अभवत् व्याघ्रः। तत्र एव व्याघ्रः मृतः अभवत्। तदा ग्रामीणाः सर्वे अपि दुर्गादासं दृष्ट्वा पृष्टवन्तः, किं भोः, नरमांसभक्षकः व्याघ्रः आगतः, भवान् तु वदति चोरः चोरः इति आक्रोशं करोति, किमेतत् इति। तदा हसन् दुर्गादासः उक्तवान्, यदि अहं व्याघ्रः आगतः इति वदेयं, भवन्तः सर्वे अपि द्वारं कीलयित्वा अन्तः उपविशेयुः। अतः अहं बुद्धि उपयोगं कृत्वा चोरः चोरः इति उक्तवान्। भवन्तः सर्वे अपि आयुधं स्वीकृत्य बहिः धावित्वा आगताः इति उक्तवान्। तदा ग्रामीणाः सर्वे अपि दुर्गादासस्य समयप्रज्ञां ज्ञात्वा तं बहुधा श्लाघितवन्तः। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद।